रत्नैकल्पितमासनम् हिमजलैः स्नानं च दिव्याम्बरम् नानारत्न विभूषितम् मृगमदामोदाङ्कितम् चन्दनम् जाजीचम्बकबिल्वपत्रचितम् पुष्पं च धूपं तथा दीपं देवतजानिधे पशुपते कृत्कल्पितं विह्यताम् सौवर्णे मणिकण्डरतरचिते पात्रे पायसं भक्ष्यं पञ्चविधं पजोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मजा विरचितम् भक्त्या प्रभा स्वीकुरु शतरं चामरलोर्युगं यजनकं चादर्शकं निर्मलं वीणाभेदिभृतङ्गकंहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाङ्गृहाण प्रभो आत्मात्मं गिरिजामरिपरिजनाः प्राणाशरीरं गृहं पूजाते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारपदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाभिरु यत्कर्म करोति तत्तदखिलम् शम्भो तव आराधनम् शम्भो तव आराधनम् शम्भो तव आराधनम्।